श्रद्धयाज्ञः समिध्यते श्रद्धया आहूयते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसे प्रियं श्रद्धेत ततः प्रियं श्रद्धेदिदासतः प्रियं भोजेषु यज्वस्विदम् उदितं कृधे यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वस्वस्माकमुदितं कृधे श्रद्धां देवा यजमाना वायुगोपा उपासते श्रद्धां हृदय्या अयाकोत्या श्रद्धया विन्दते वसु श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्तिनं परे श्रद्धां सूर्यस्य निमृच श्रद्धे श्रद्धापजेहनाः हरिः ॐ शान्तिः शान्तिः शान्तिः।